इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सुरेश चन्द शर्मा। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी प्रोक्तवान् यत् अमृतकालस्य कर्तव्यकाले परिवर्तन सम्बद्ध पदक्षेपाः नवयुगे प्रवेशाय अत्यावश्यकाः। प्रधानमन्त्री नरेन्द्र मोदी अद्य आभासीय माध्यमेन उत्तरप्रदेशस्य बस्ती जनपदे सांसद क्रीडा महाकुम्भः 22-23 इत्येतस्य द्वितीय चरणस्य उद्घाटनं विधास्यति। भारतीय जनता पार्टी दलाध्यक्षस्य जेपी नड्डा वर्यस्य कार्यकालः अग्रिमवर्षीय जून मासं यावत् वर्धितः। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः अद्य प्रभृति मालदीव श्रीलंका देशयोः त्रिदिवसीयायाम् आधिकारिक यात्रायाम् भविष्यति। अपि च क्रीडावार्तासु क्रिकेट क्रीडायाम् भारत न्यूजीलैण्डयोः मध्ये अनुवर्तमानायाः त्रिस्पर्धात्मिकायाः एकदिवसीय श्रृंखलायाः प्रथमा स्पर्धा अद्य क्रीडिष्यते। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी प्रोक्तवान् यत् अमृतकालस्य कर्तव्यकाले परिवर्तन सम्बद्ध पदक्षेपाः नवयुगे प्रवेशाय अत्यावश्यकाः सन्ति। प्रधानमन्त्री नरेन्द्र मोदी भाजपा दलस्य राष्ट्रियोपवेशनं सम्बोधयन् प्रोक्तवान् यत् भारतं सम्प्रति सर्वोत्तम युगे प्रविशति, अथ दलस्य कार्यकर्तारः देशसेवायै पूर्णरूपेण समर्पिताः स्युः। प्रधानमन्त्री प्रोक्तवान् यत् एतत् अमृतकालं कर्तव्यकाले परिवर्त्य एव देशं अग्रे संवर्धयितुं शक्यते। प्रधानमन्त्री नरेन्द्र मोदी अद्य आभासीय माध्यमेन उत्तरप्रदेशस्य बस्ती जनपदे सांसद क्रीडा महाकुम्भः 22-23 इत्येतस्य द्वितीय चरणस्य उद्घाटनं विधास्यति। एतस्मिन् क्रीडा महाकुम्भे मल्लयुद्धं यष्टिकन्दुकक्रीडा पादकन्दुकक्रीडा इत्यादयः विविधाः क्रीडाः समायोजयिष्यन्ते। एतदतिरिच्य एतस्मिन् क्रीडा महाकुम्भे निबन्धलेखनं कलाकृति निर्माणं सदृशाः विविधाः प्रतियोगिताः अपि समायोजयिष्यन्ते। भाजपा दलाध्यक्षस्य जेपी नड्डा वर्यस्य कार्यकालः अग्रिमवर्षीय जून मासं यावत् वर्धितः। दलस्य राष्ट्रिय कार्यकारिणी उपवेशने सर्वसम्मत्या कार्यकाल वर्धन सम्बद्धः निर्णयः गृहीतः। वार्ताहरान् सम्बोधयन् केन्द्रीयः गृहमन्त्री दलस्य वरिष्ठो नेता च अमितशाहः प्रोक्तवान् यत् प्रधानमन्त्रिणः श्रीनरेन्द्रमोदिनः दलाध्यक्षस्य नड्डावर्यस्य च नेतृत्वे भारतीय जनता पार्टी दलं प्रचण्ड जनादेशेन विजयाभिमुखं भविष्यति। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः अद्य प्रभृति मालदीव श्रीलंका देशयोः त्रिदिवसीयायाम् आधिकारिक यात्रायाम् भविष्यति। मालदीवस्य स्वीय यात्रावधौ श्रीजयशंकरः राष्ट्रपतिना इब्राहिम मोहम्मद सोलिह इत्यमुना सह मेलनं करिष्यति। सहैव तत्रत्येन विदेशमन्त्रिणा अब्दुल्ला शाहिद इत्यमुना सह चर्चां विधास्यति। अथ श्रीलंकायाः स्वीय यात्रावधौ श्रीजयशंकरः राष्ट्रपतिना रानिल विक्रमसिंह इत्यमुना अथ प्रधानमन्त्रिणा दिनेश गुणवर्धने इत्यमुना च सह मेलनं विधास्यति। असौ विदेशमन्त्रिणा एमयूएम इत्यमुना सह अपि विचार विमर्शं करिष्यति। एतस्मिन् विचार विमर्शे भारत श्रीलंकयोः सहभागित्व सम्बद्धेषु सर्वेषु भागेषु चर्चा सम्भाव्यते। अन्ते च क्रीडावार्तासु क्रिकेट क्रीडायां भारत न्यूजीलैण्डयोः मध्ये अनुवर्तमानायाः त्रिस्पर्धात्मिकायाः एकदिवसीय श्रृंखलायाः प्रथमा स्पर्धा अद्य क्रीडिष्यते। हैदराबादस्य राजीव गांधी क्रीडांगणे एषा स्पर्धा स्थानीय समयानुसारेण मध्याह्ने 1:30 समारप्स्यते। इति वार्ताः।